स्वागतम शुभस्वागतम सर्वेभ्यः छात्रेभ्यः। अद्य वयं संस्कृत कक्षायां सप्तम्यां कक्षायां त्रिवर्णः ध्वजः इति पाठस्य अध्ययनं कुर्वन्तः स्मः। एतस्य पाठस्य अध्ययनं कृत्वा गतकक्षायाम् अस्माभिः अभ्यासः अपि समापितः। अद्य पुनः अभ्यासम् अग्रिमभागं पठामः। अधोलिखितेषु वाक्येषु किञ्चित् स्थूलं करिष्यामि। अधोलिखितेषु वाक्येषु किं करणीयम्? अधोलिखितेषु वाक्येषु रेखाङ्कितपदानि आधृत्य प्रश्ननिर्माणं कुरुताम्। प्रश्ननिर्माणकरणात् पूर्वम् अस्माभिः ये रेखाङ्किताः शब्दाः सन्ति तेषां ज्ञानं सम्यक् सम्पादनीयम्। टु फ्रेम् द क्वश्चन् फस्ट् इम्पार्टेण्ट् थिङ्ग् इस् टु नो द वर्ड्स् विच् आर् अण्डर्लैन्ड् वेरि वेल्। दट् मीन्स् यु मस्ट् नो वेदर् These words are in Pullinga, Strilinga, Napumsakalinga. If they are in Pullinga, Strilinga, Napumsakalinga, if you identified, then you should know in which Vibhakti they are. Prathama, Dvitiya, Tritiya, Chaturthi, Panchami, Shashti, Saptami Vibhaktishu. Kasyam Vibhaktau, Tat Padam Vartate Iti Gnatavyam. Then you should know in which Vachana it is there. Then automatically with the knowledge of Kim Shabda, you will find out the this one, frame the question. Any word which refers to the place, any place, then you should frame the question like kutra. If any word refers to the time, then you should frame the question like kada. Any word refers to the numbers, sankhyavachaka shabdasya kati iti asmabhihi prashna nirmanam karniyam. Idanim pashyamaha asmakam trivarna dhvajaha vishva vijayi bhavet iti prathamam vakyam. Swadharmat pramadam vayam na kuryama iti dvitiyam vakyam. एतत् सर्वम् अस्माकं नेतॄणां सद्बुद्धेः सत्फलम् इति तृतीयं। शत्रूणां समक्षं विजयः सुनिश्चितः भवेत् इति चतुर्थं वाक्यं। प्रथमं वाक्यं पश्यामः। अस्माकं त्रिवर्णध्वजः विश्वविजयी भवेत्। अत्र त्रिवर्णध्वजः अकारान्तः पुल्लिङ्गः, यथा बालकः बालकौ बालकाः इतिवत्, रामः रामौ रामाः इतिवत्। तस्य किं शब्दः किं भवति? अकारान्तः पुल्लिङ्गस्य मकारान्त पुल्लिङ्गे किं शब्दः भवति? कः, कौ, के। त्रिवर्णध्वजः अह कः? अस्माकं कः विश्वविजयी भवेत्। शब्दनिर्माणं किं भवति? अस्माकं कः विश्वविजयी भवेत्। पुनः स्वधर्मात् प्रमादं वयं न कुर्याम। यदा वयं कर्ता अस्ति, प्रमादम् इति कर्म अस्ति, तस्मात् प्रमादं द्वितीया विभक्ति एकवचनं। प्रमादः, प्रमादौ, प्रमादाः, प्रमादं द्वितीया विभक्ति एकवचनं। कः, कौ, के, कं, कौ, कान् इति भवति। तस्मात् स्वधर्मात् कं वयं न कुर्याम। प्रमादं कम्। एतत् सर्वम् अस्माकं नेतॄणां सद्बुद्धेः सत्फलम्। अत्र रेखाङ्कितं पदम् अस्ति सद्बुद्धेः। सद्बुद्धि शब्दः इकारान्तः स्त्रीलिङ्गशब्दः अस्ति। सद्बुद्धेः इति षष्ठीविभक्ति एकवचनं भवति।
बुद्धि बुद्धि बुद्धयः बुद्धिं बुद्धि बुद्धिः बुद्ध्या बुद्धिभ्यां बुद्धिभिः बुद्धे बुद्धिभ्यां बुद्धिभ्यः बुद्ध्याः बुद्धिभ्यां बुद्धिभ्यः बुद्धेः बुद्ध्योः बुद्धीनां बुद्धौ बुद्ध्योः बुद्धिषु इति भवति बुद्धेः सद्बुद्धेः इति षष्ठी विभक्ति एकवचनं तस्य किं शब्दस्य स्त्रीलिङ्गे स्वीकर्तव्यं काके काः कामके काः कया काभ्यां काभिः कस्यै काभ्यां काभ्यः कस्याः काभ्यां काभ्यः कस्याः कयोः कासां सद्बुद्धेः इत्यस्य कस्याः इति भवति शत्रूणां समक्षं विजयः सुनिश्चितः भवेत् शत्रूणां गुरूणाम् इतिवत् एवं रामाणां भवन्तः जानन्ति एव षष्ठी विभक्ति बहुवचनं षष्ठी विभक्ति बहुवचनं किं शब्दः किं भवति कः कौके कं कौकान् केन काभ्यां कैः कस्मै काभ्यां केभ्यः कस्मात् काभ्यां केभ्यः कस्य कयोः केषाम् इति भवति कस्य कयोः केषाम् इत्यत्र कस्य कयोः केषां तस्मात् बहुवचनम् अस्ति इत्यस्मात् शत्रूणां केषां केषां समक्षं विजयः सुनिश्चितः भवेत् पुनरेकवारं वदामि अस्माकं त्रिवर्णध्वजः विश्वविजयी भवेत् अस्माकं कः विश्वविजयी भवेत् स्वधर्मात् प्रमादं वयं न कुर्याम स्वधर्मात् कं वयं न कुर्याम अथवा किं वयं न कुर्याम एतत् सर्वम् अस्माकं नेतॄणां सद्बुद्धेः फलम् एतत् सर्वम् अस्माकं नेतॄणां कस्याः सत्फलं सद्बुद्धेः कस्याः शत्रूणां समक्षं विजयः सुनिश्चितः भवेत् केषां समक्षं विजयः सुनिश्चितः भवेत् त्रिवर्णध्वजः कः प्रमादं कं स्वद्बुद्धेः कस्याः शत्रूणां केषाम् इति भवति इदानीं वयम् उदाहरणम् अनुसृत्य समुचितैः पदैः रिक्तस्थानानि पूरयत अर्थात् आकारान्तस्त्रीलिङ्गशब्दाः सन्ति लता लते लताः लतां लते लताः लतया लताभ्यां लताभिः लतायै लताभ्यां लताभ्यः लतायाः लताभ्यां लताभ्यः लतायाः लतयोः लतानां लतायां लतयोः लतासु इति भवन्तः आकारान्तस्त्रीलिङ्गशब्दं जानन्ति इन् सिक्स्त् क्लास् यु हेव् लर्न्ट् द लता शब्द अण्ड् बालिका शब्द सो लैक् दट् हियर् डिफ़रेण्ट् विभक्तीस् आर् गिवन् दीस् वर्ड्स् यु हेव् टु रैट् वित् डिफ़रेण्ट् विभक्तीस् जस्ट् लैक् एक्साम्पल् पट्टिका षष्ठी विभक्ति पट्टिकायाः पट्टिकयोः पट्टिकानाम् इति भवति अग्निशिखा सप्तमी विभक्ति अग्निशिखायाम् अग्निशिखयोः अग्निशिखासु अग्निशिखायाम् अग्निशिखयोः अग्निशिखासु लतायां लतयोः लतासु अग्निशिखायाम् अग्निशिखयोः अग्निशिखासु एवं सभा चतुर्थी विभक्तिः लतायै लताभ्यां लताभ्यः एवं सभायै सभाभ्यां सभाभ्यः सभायै सभाभ्यां सभाभ्यः इति भवति अहिंसा इति द्वितीया विभक्तिः अहिंसां लतां लते लताः अहिंसाम् अहिंसे अहिंसाः इति भवति सफलता पञ्चमी विभक्तिः सफलताय लतायाः लताभ्यां लताभ्यः सफलतायाः सफलताभ्यां सफलताभ्यः इति भवति सूचिकां तृतीया विभक्तिः लतया लताभ्यां लताभिः सूचिकया सूचिकाभ्यां सूचिकाभिः इति भवति
पट्टिकायाः पट्टिकयोः पट्टिकानाम् अग्निशिका सप्तमी अग्निशिकायाम् अग्निशिकयोः अग्निशिकासु सभा चतुर्थी विभक्तौ सभायै सभाभ्याम् सभाभ्यः अहिंसा द्वितीया विभक्ति अहिंसाम् अहिंसे अहिंसाः सफलता पंचमी विभक्ति सफलतायाः सफलताभ्याम् सफलताभ्यः सूचिका तृतीया विभक्ति सूचिकया सूचिकाभ्याम् सूचिकाभिः इति भवति। समुचित मेलनं कृत्वा लिखता नौ मैच दि फॉलोइंग यथा केशरवर्णः शौर्यस्य त्यागस्य च सूचकः हरितवर्णः सुषमायाः उर्वरतायाः सूचकः अशोकचक्रं प्रगतेः न्यायस्य च प्रवर्तकम् त्रिवर्णध्वजः स्वाधीनतायाः राष्ट्रगौरवस्य च प्रतीकः त्रिवर्णध्वजस्य स्वीकरणं 22 जुलै 47 अधिक 1900 वर्षे जातम्। स्पष्टं पुनः केशरवर्णः शौर्यस्य त्यागस्य सूचकः हरितवर्णः सुषमायाः उर्वरतायाः सूचकः अशोकचक्रं प्रगतेः न्यायस्य च प्रवर्तकम् त्रिवर्णध्वजः स्वाधीनतायाः राष्ट्रगौरवस्य च प्रतीकः त्रिवर्णध्वजस्य स्वीकरणं 22 जुलै 47 अधिक 1900 वर्षे जातम् इति भवन्तः जानन्ति। एवम् अभ्यासः समाप्तः वर्तते। भवन्तः स्पष्टतया पठन्तु। इदानीम् अहं भवतां कृते सोमवासरे भविष्यमानपरीक्षायाः विषये किञ्चित् वक्तुम् इच्छामि। भवन्तः सर्वे जानन्ति एव प्रथमः पाठः द्वितीयः पाठः च परीक्षार्थम् आगमिष्यति। प्रथमः पाठः अस्ति सुभाषितानि, तत्र 6 सुभाषितानि वर्तन्ते। अनन्तरं द्वितीयः पाठः अस्ति दुर्बुद्धिः विनश्यति इति। एतयोः द्वयोः पाठयोः अभ्यासे स्थिताः प्रश्नाः 5 आगमिष्यन्ति, खलु 5 आगमिष्यन्ति। यथा मया पूर्वमेव उक्तम् अस्ति, 5 आगच्छन्ति, 5 आगच्छन्ति। एवमेव भवतां कृते स्पष्टं भविष्यति। एकपदेन लिखता इति प्रश्नाः सन्ति, भवन्तः पूर्णवाक्येन लिखितुं प्रयत्नं कुर्वन्तु। यथाशक्ति साधूनि उत्तराणि सुस्पष्टरूपेण लिखन्तु। सो मै डियर् बाय्स्, इन् द टुमारोस् एग्साम् देर् विल् बि 15 इट् विल् बि कमिङ्ग् फ्रम् 2 सुभाषितानि अण्ड् दुर्बुद्धिः विनश्यति। देर् आर् 3 ईच् मैन् हेस् गाट् 5 that is question and answers from these 2 it will come. You have to write neatly. After writing each question, leave the space correctly. For after the each main, leave 2 and as possible write in a single sheet neatly. Understood? So sandhi vichedam kuruta is given. So in that some examples are taken from the text, some are from the general. So be careful, and if you want to learn more, look for my YouTube channel KG Mahesh Maheshyam Sanskritam. There your previous lessons also available. So the exercises part which I have explained, go through that, then you have to write it thoroughly. भवतु शुभदिनं, भवतु अनुदिनम्। एनी डौट्स् आर् देर्, यु आर् मोस्ट् वेल्कम्, बट् आस्क् आन् द वाट्सप्। सो बिकास् ड्यूरिङ्ग् द क्लास् अवर्स् ऐ विल् बि बिज़ि इन् रेकार्डिङ्ग् अदर् क्लासस् टू। भवतु शुभदिनं, भवतु अनुदिनं। धन्यवादाः।